नारायण दिस इज गोदा स्तुति स्टेप थ्री श्रीमान वेंकटनाथार्य कवितार्किक केसरी वेदांताचार्य वर्यो मे सन्निधत्तां सदा हृदि श्री विष्णु चित्त कुल नंदन कल्पवल्ली श्री रंगराज हरिचंदन योग दृश्याम श्री विष्णु चित्त कुल नंदन कल्पवल्लीम श्री रंगराज हरिचंदन योग दृश्याम श्री विष्णु चित्त कुल नंदन कल्पवल्लीम श्री रंगराज हरिचंदन योग दृश्याम साक्षात् क्षमां करुणया कमलामिवान्याम गोदामनन्य शरणः शरणं प्रपद्ये साक्षात् क्षमां करुणया कमलामिवान्यां गोदामनन्य शरणः शरणं प्रपद्ये साक्षात् क्षमां करुणया कमलामिवान्यां गोदामनन्य शरणः शरणं प्रपद्ये वैदेशिकश्रुतिगिरामपि भूयसीनां वर्णेषु माति महिमा नहिमा दृशां ते वैदेशिकश्रुतिगिरामपि भूयसीनां वर्णेषु माति महिमा नहिमा दृशां ते वैदेशिकश्रुतिगिरामपि भूयसीनां वर्णेषु माति महिमा नहिमा दृशां ते इत्थं विदन्तमपि मां सहसैव गोदे मौनद्रुहो मुखरयन्ति गुणास्त्वदीयाः इत्थं विदन्तमपि मां सहसैव गोदे मौनद्रुहो मुखरयन्ति गुणास्त्वदीयाः इत्थं विदन्तमपि मां सहसैव गोदे मौनद्रुहो मुखरयन्ति गुणास्त्वदीयाः त्वत्प्रेयसश्रवणयोरमृतायमानां तुल्यां त्वदीयमनिनोपुरसिञ्जितानां त्वत्प्रेयसश्रवणयोरमृतायमानां तुल्यां त्वदीयमनिनोपुरसिञ्जितानां त्वत्प्रेयसश्रवणयोरमृतायमानां तुल्यां त्वदीयमनिनोपुरसिञ्जितानां गोदे त्वमेव जननि त्वदभीष्टवारहां वाचं प्रसन्न मधुरां मम संविधेहि गोदे त्वमेव जननि त्वदभीष्टवारहां वाचं प्रसन्न मधुरां मम संविधेहि गोदे त्वमेव जननि त्वदभीष्टवारहां वाचं प्रसन्न मधुरां मम संविधेहि कृष्णान्वयेन दधति यमुनानुभावम् तीर्थैर्यथावदवहाह्य सरस्वतीं ते कृष्णान्वयेन दधतीं यमुनानुभावं तीर्थैर्यथावदवहाह्य सरस्वतीं ते कृष्णान्वयेन दधतीं यमुनानुभावं तीर्थैर्यथावदवहाह्य सरस्वतीं ते गोदेविकस्वरधियां भवती कटाक्षात् वाचस्फुरन्ति मकरन्दमुचः कवीनां गोदेविकस्वरधियां भवती कटाक्षात् वाचस्फुरन्ति मकरन्दमुचः कवीनां गोदेविकस्वरधियां भवती कटाक्षात् वाचस्फुरन्ति मकरन्दमुचः कवीनां अस्मादृशामपकृतौ चिरदीक्षितानाम् अह्नाय देवि दयते यदसौ मुकुन्दः अस्मादृशामपकृतौ चिरदीक्षितानाम् अह्नाय देवि दयते यदसौ मुकुन्दः अस्मादृशामपकृतौ चिरदीक्षितानाम् अह्नाय देवि दयते यदसौ मुकुन्दः तन्निश्चितं नियमितस्तव मौलिदाम्ना तन्त्री निनाद मधुरैश्च गिरां निगुम्भैः
तन्निश्चितं नियमितस्तव मौलिदाम्ना तन्त्री निनाद मधुरैश्च गिरां निगुम्भैः तन्निश्चितं नियमितस्तव मौलिदाम्ना तन्त्री निनाद मधुरैश्च गिरां निगुम्भैः शोणाधरेऽपि कुचयोरपि तुङ्गभद्रा वाचां प्रवाहनिवहेऽपि सरस्वती त्वम् शोणाधरेऽपि कुचयोरपि तुङ्गभद्रा वाचां प्रवाहनिवहेऽपि सरस्वती त्वम् शोणाधरेऽपि कुचयोरपि तुङ्गभद्रा वाचां प्रवाहनिवहेऽपि सरस्वती त्वम् अप्राकृतैरपि रसैर्विरजास्वभावात् गोदापि देवि कमितुर्ननु नर्मदासी अप्राकृतैरपि रसैर्विरजास्वभावात् गोदापि देवि कमितुर्ननु नर्मदासी अप्राकृतैरपि रसैर्विरजास्वभावात् गोदापि देवि कमितुर्ननु नर्मदासी वल्मीकतश्रवणतो वसुधात्मनस्ते जातो बभूव स मुनिः कविसार्वभौमः वल्मीकतश्रवणतो वसुधात्मनस्ते जातो बभूव स मुनिः कविसार्वभौमः वल्मीकतश्रवणतो वसुधात्मनस्ते जातो बभूव स मुनिः कविसार्वभौमः गोदे किमद्भुतमिदं यदमीस्वदन्ते वक्त्रारविन्दमकरन्दनिभाः प्रबन्धाः गोदे किमद्भुतमिदं यदमीस्वदन्ते वक्त्रारविन्दमकरन्दनिभाः प्रबन्धाः गोदे किमद्भुतमिदं यदमीस्वदन्ते वक्त्रारविन्दमकरन्दनिभाः प्रबन्धाः भोक्तुं तव प्रियतमं भवतीव गोदे भक्तिं निजां प्रणयभावनया गृणन्तः भोक्तुं तव प्रियतमं भवतीव गोदे भक्तिं निजां प्रणयभावनया गृणन्तः भोक्तुं तव प्रियतमं भवतीव गोदे भक्तिं निजां प्रणयभावनया गृणन्तः उच्चावचैर्विरहसङ्गमजैरुदन्तैः शृङ्गारयन्ति हृदयं गुरवस्त्वदीयाः उच्चावचैर्विरहसङ्गमजैरुदन्तैः शृङ्गारयन्ति हृदयं गुरवस्त्वदीयाः उच्चावचैर्विरहसङ्गमजैरुदन्तैः शृङ्गारयन्ति हृदयं गुरवस्त्वदीयाः मातः समुत्थितवतीम् अधिविष्णुचित्तम् विश्वोपजीव्यमृतं वचसा दुहानाम् मातः समुत्थितवतीमधिविष्णुचित्तं विश्वोपजीव्यमृतं वचसा दुहानाम् मातः समुत्थितवतीमधिविष्णुचित्तं विश्वोपजीव्यमृतं वचसा दुहानाम् तापच्छिदं हिमरुचेरिव मूर्तिमन्याम् सन्तः पयोधि दुहितुः सहजां विदुस्त्वाम् तापच्छितं हिमरुचेरिव मूर्तिमन्यां सन्तः पयोधि दुहितुः सहजां विदुस्त्वाम् तापच्छितं हिमरुचेरिव मूर्तिमन्यां सन्तः पयोधि दुहितुः सहजां विदुस्त्वाम् तातस्तुते मधुभिदस्तुतिलेशवश्यात् कर्णामृतैस्तुतिशतैरणवाप्तपूर्वम् तातस्तुते मधुभितस्तुतिलेशवश्यात् कर्णामृतैस्तुतिशतैरणवाप्तपूर्वम् तातस्तुते मधुभितस्तुतिलेशवश्यात्
शिखर्नामृते स्तुतिशतैरनवाप्तपूर्वम् त्वन्मौलिगन्धसुभगामुपहृत्य मालां लेभे महत्तरपदानुगुणं प्रसादम् त्वन्मौलिगन्धसुभगामुपहृत्य मालां लेभे महत्तरपदानुगुणं प्रसादम् त्वन्मौलिगन्धसुभगामुपहृत्य मालां लेभे महत्तरपदानुगुणं प्रसादम् दिग्दक्षिणापि परिपत्रिम पुण्यलभ्यात् सर्वोत्तरा भवति देवि तवावतारात् दिग्दक्षिणापि परिपत्रिम पुण्यलभ्यात् सर्वोत्तरा भवति देवि तवावतारात् दिग्दक्षिणापि परिपत्रिम पुण्यलभ्यात् सर्वोत्तरा भवति देवि तवावतारात् यत्रैव रङ्गपतिना बहुमानपूर्वं निद्रालुनापि नियतं निहिताः कटाक्षाः यत्रैव रङ्गपतिना बहुमानपूर्वं निद्रालुनापि नियतं निहिता कटाक्षाः यत्रैव रङ्गपतिना बहुमानपूर्वं निद्रालुनापि नियतं निहिता कटाक्षाः रायेण देवि भवति व्यपदेशयोगात् गोदावरी जगदिदं पयसा पुनीते प्रायेण देवि भवति व्यपदेशयोगात् गोदावरी जगदिदं पयसा पुनीते प्रायेण देवि भवति व्यपदेशयोगात् गोदावरी जगदिदं पयसा पुनीते यस्यां समेत्य समयेषु चिरं निवासात् भागीरथी प्रभृतयोऽपि भवन्ति पुण्याः यस्यां समेत्य समयेषु चिरं निवासात् भागीरथी प्रभृतयोऽपि भवन्ति पुण्याः यस्यां समेत्य समयेषु चिरं निवासात् भागीरथी प्रभृतयोऽपि भवन्ति पुण्याः नाहेशयः सुतनुपक्षिरथः कथं ते जातस्वयं वरपतिः पुरुषः पुराणः नागेशयः सुतनुपक्षिरथः कथं ते जातस्वयं वरपतिः पुरुषः पुराणः नागेशयः सुतनुपक्षिरथः कथं ते जातस्वयं वरपतिः पुरुषः पुराणः एवं विधा समुचितं प्रणयं भवत्याः सन्दर्शयन्ति परिहासगिरःसखीनाम् एवं विधा समुचितं प्रणयं भवत्याः सन्दर्शयन्ति परिहासगिरःसखीनाम् एवं विधा समुचितं प्रणयं भवत्याः सन्दर्शयन्ति परिहासगिरःसखीनाम् त्वद्भुक्तमाल्यसुरभीकृतचारुमौलेः हित्वा भुजान्तरगतामपि वैजयन्ती त्वद्भुक्तमाल्यसुरभीकृतचारुमौलेः हित्वा भुजान्तरगतामपि वैजयन्तीं त्वद्भुक्तमाल्यसुरभीकृतचारुमौलेः हित्वा भुजान्तरगतामपि वैजयन्तीं त्वत्युस्तवेश्वरिमितः प्रतिघातलोलाः बर्हातपत्ररुचिमा रचयन्ति भृङ्गाः पत्युस्तवेश्वरमितः प्रतिघातलोलाः बर्हातपत्ररुचिमा रचयन्ति भृङ्गाः पत्युस्तवेश्वरिमितः प्रतिघातलोलाः बर्हातपत्ररुचिमा रचयन्ति भृङ्गाः आमोदवत्यपि सदा हृदयं गमापि रागान्वितापि ललितापि गुणोत्तरापि आमोदवत्यपि सदा हृदयं गमापि रागान्वितापि ललितापि गुणोत्तरापि
आमोदवत्यपि सदा हृदयं गमापि रागान्वितापि ललितापि गुणोत्तरापि मौलिष्टजातवकुन्द किरीटभाजा गोदे भवत्य धरिता खलु वै जयन्ती मौलिष्टजातव मुकुन्द किरीटभाजा गोदे भवत्य धरिता खलु वै जयन्ती मौलिष्टजातव मुकुन्द किरीटभाजा गोदे भवत्य धरिता खलु वै जयन्ती त्वन्मौलिदामनि विभो शिरसा गृहीते स्वच्छंद कल्पित सपीति रस प्रमोदाः त्वन्मौलिधामनि विभोः शिरसा गृहीते स्वच्छंद कल्पित सपीति रस प्रमोदाः त्वन्मौलिधामनि विभोः शिरसा गृहीते स्वच्छंद कल्पित सपीति रस प्रमोदाः मञ्जुस्वना मधुलिहो विदधु स्वयं ते स्वयंवरं कमपि मंगलतूर्य घोषम् मञ्जुस्वना मधुलिहो विदधु स्वयं ते स्वयंवरं कमपि मंगलतूर्य घोषम् मञ्जुस्वना मधुलिहो विदधु स्वयं ते स्वयंवरं कमपि मंगलतूर्य घोषम् विश्वायमान रजसा कमलेन नाभौ वक्षस्थले च कमलास्तन चन्दनेन विश्वायमान रजसा कमलेन नाभौ वक्षस्थले च कमलास्तन चन्दनेन विश्वायमान रजसा कमलेन नाभौ वक्षस्थले च कमलास्तन चन्दनेन आमोदितोऽपि निगमैर्विभुरङ्घ्रियुग्मे धत्तेन तेन शिरसा तव मौलिमालाम् आमोदितोऽपि निगमैर्विभुरङ्घ्रियुग्मे धत्तेन तेन शिरसा तव मौलिमालाम् आमोदितोऽपि निगमैर्विभुरङ्घ्रियुग्मे धत्तेन तेन शिरसा तव मौलिमालाम् चूडापदेन परिगृह्य तवोत्तरीयम् मालामपि त्वदलकैरधिवास्य दत्ताम् चूडापदेन परिहृत्य तवोत्तरीयम् मालामपि त्वदलकैरधिवास्य दत्ताम् चूडापदेन परिहृत्य तवोत्तरीयम् मालामपि त्वदलकैरधिवास्य दत्ताम् प्रायेण रङ्गपतिरेष बिभर्ति गोदे सौभाग्यसम्पदभिषेकमहाधिकारम् प्रायेण रङ्गपतिरेष बिभर्ति गोदे सौभाग्यसम्पदभिषेकमहाधिकारम् प्रायेण रङ्गपतिरेष बिभर्ति गोदे सौभाग्यसम्पदभिषेकमहाधिकारम् तुङ्गैरकृत्रिमघिरस्वयमुत्तमाङ्गैः यं सर्वगन्ध इति सादरमुद्वहन्ति तुङ्गैरकृत्रिमघिरस्वयमुत्तमाङ्गैः यं सर्वगन्ध इति सादरमुद्वहन्ति तुङ्गैरकृत्रिमघिरस्वयमुत्तमाङ्गैः यं सर्वगन्ध इति सादरमुद्वहन्ति आमोदमन्यमधिगच्छति मालिकाभिः सोऽपि त्वदीय कुटिलालकवासिताभिः आमोदमन्यमधिगच्छति मालिकाभिः सोऽपि त्वदीय कुटिलालकवासिताभिः आमोदमन्यमधिगच्छति मालिकाभिः सोऽपि त्वदीय कुटिलालकवासिताभिः धन्ये समस्तजगतां पितुरुत्तमाङ्गे त्वन्मौलिमाल्य भरसंभरणेन भूयः धन्ये समस्तजगतां पितुरुत्तमाङ्गे त्वन्मौलिमाल्य भरसंभरणेन भूयः धन्ये समस्तजगतां पितुरुत्तमाङ्गे
त्वन्मौलिमाल्यभरसंभरणेन भूयः इन्दीवरष्टजमिव दधति त्वदीयानि आकेकराणि बहुमान विलोकितानि इन्दीवरस्रजमिव दधति त्वदीयानि आकेकराणि बहुमान विलोकितानि इन्दीवरस्रजमिव दधति त्वदीयानि आकेकराणि बहुमान विलोकितानि रङ्गेश्वरस्य तव च प्रणयानुबन्धात् अन्योन्यमाल्यपरिवृत्तिम् अभिष्टुवन्तः रङ्गेश्वरस्य तव च प्रणयानुबन्धात् अन्योन्यमाल्यपरिवृत्तिमभिष्टुवन्तः रङ्गेश्वरस्य तव च प्रणयानुबन्धात् अन्योन्यमाल्यपरिवृत्तिमभिष्टुवन्तः वाचालयन्ति वसुधेरसिकास्त्रिलोकी न्यूनाधिकत्वसमता विषयैर्विवादैः वाचालयन्ति वसुधेरसिकास्त्रिलोकीं न्यूनाधिकत्वसमताविषयैर्विवादैः वाचालयन्ति वसुधेरसिकास्त्रिलोकीं न्यूनाधिकत्वसमताविषयैर्विवादैः दूर्वादलप्रतिमया तव देहकान्त्या गोरोचनारुचिरया च रुचेन्दिरायाः दूर्वादलप्रतिमया तव देहकान्त्या गोरोचनारुचिरया च रुचेन्दिरायाः दूर्वादलप्रतिमया तव देहकान्त्या गोरोचनारुचिरया च रुचेन्दिरायाः आसीदनुज्झितशिखावलकण्ठशोभम् माङ्गल्यदं प्रणमतां मधुवैरिगात्रम् आसीदनुज्झितशिखावलकण्ठशोभं माङ्गल्यदं प्रणमतां मधुवैरिगात्रम् आसीदनुज्झितशिखावलकण्ठशोभं माङ्गल्यदं प्रणमतां मधुवैरिगात्रम् अर्च्यं समर्च्य नियमैर्निहमप्रसूनैः नाथं त्वया कमलया च शमे इवांसम् अर्च्यं समर्च्य नियमैर्निगमप्रसूनैः नाथं त्वया कमलया च शमे इवांसम् अर्च्यं समर्च्य नियमैर्निगमप्रसूनैः नाथं त्वया कमलया च समे इवांसम् मातश्चिरं निरविशन्निजमाधिराज्यम् मान्यामनुप्रभृतयोऽपि महीक्षितस्ते मातश्चिरं निरविशन्निजमाधिराज्यम् मान्यामनुप्रभृतयोऽपि महीक्षितस्ते मातश्चिरं निरविशन्निजमाधिराज्यं मान्यामनुप्रभृतयोऽपि महीक्षितस्ते आर्द्रापराधिनिजनेऽप्यभिरक्षणार्थं रङ्गेश्वरस्य रमया विनिवेद्यमाने आर्द्रापराधिनिजनेऽप्यभिरक्षणार्थं रङ्गेश्वरस्य रमया विनिवेद्यमाने आर्द्रापराधिनिजनेऽप्यभिरक्षणार्थं रङ्गेश्वरस्य रमया विनिवेद्यमाने पार्श्वे परत्र भवति यदि तत्र नासीत् प्रायेण देवि वदनं परिवर्तितं स्यात् पार्श्वे परत्र भवति यदि तत्र नासीत् प्रायेण देवि वदनं परिवर्तितं स्यात् पार्श्वे परत्र भवति यदि तत्र नासीत् प्रायेण देवि वदनं परिवर्तितं स्यात् गोदे गुणैरपनयन् प्रणतापराधान् भ्रूक्षेपयेव तव भोगरसानुकूलः गोदे गुणैरपनयन् प्रणतापराधान्
ब्रूक्षेप एव तव भोगरसानुकूलः गोदे गुणैरपनयन् प्रणतापराधान् ब्रूक्षेप एव तव भोगरसानुकूलः कर्मानुबन्धिफलदानरतस्य भर्तुः स्वातन्त्र्यदुर्व्यसनमर्मभिदानिदानम् कर्मानुबन्धिफलदानरतस्य भर्तुः स्वातन्त्र्यदुर्व्यसनमर्मभिदानिदानम् कर्मानुबन्धिफलदानरतस्य भर्तुः स्वातन्त्र्यदुर्व्यसनमर्मभिदानिदानम् रंगे तटिद्गुणवतो रमयैव गोदे कृष्णां बुधस्य घटितां कृपया सुवृष्ट्या रंगे तटिद्गुणवतो रमयैव गोदे कृष्णां बुधस्य घटितां कृपया सुवृष्ट्या रंगे तटिद्गुणवतो रमयैव गोदे कृष्णां बुधस्य घटितां कृपया सुवृष्ट्या दौर्गत्य दुर्विष विनाश सुधानदीं त्वां संतः प्रपद्य समयन्त्यचिरेन तापान् दौर्गत्य दुर्विष विनाश सुधानदीं त्वां संतः प्रपद्य समयन्त्यचिरेन तापान् दौर्गत्य दुर्विष विनाश सुधानदीं त्वां संत प्रपद्य समयन्त्यचिरेण तापान् जातापराधमपि मामनुकम्प्य गोदे गोप्त्री यदि त्वमसि युक्तमिदं भवत्याः जातापराधमपि मामनुकम्प्य गोदे गोप्त्री यदि त्वमसि युक्तमिदं भवत्याः जातापराधमपि मामनुकम्प्य गोदे गोप्त्री यदि त्वमसि युक्तमिदं भवत्याः वात्सल्यनिर्भरतया जननी कुमारं स्तन्येन वर्धयति दष्टपयोधरापि वात्सल्यनिर्भरतया जननी कुमारं स्तन्येन वर्धयति दष्टपयोधरापि वात्सल्यनिर्भरतया जननी कुमारं स्तन्येन वर्धयति दष्टपयोधरापि शतमखमणिनीला चारुकल्हारहस्ता स्तनभरनमिताङ्गी सान्द्रवात्सल्यसिन्धुः शतमखमणिनीला चारुकल्हारहस्ता स्तनभरनमिताङ्गी सान्द्रवात्सल्यसिन्धुः शतमखमणिनीला चारुकल्हारहस्ता स्तनभरनमिताङ्गी सान्द्रवात्सल्यसिन्धुः अलकविनिहितभिस्रग्भिराकृष्टनाथ विलसतु हृदि गोदा विष्णुचित्तात्मजानः अलकविनिहिताभिस्रग्भिराकृष्टनाथ विलसतु हृदि गोदा विष्णुचित्तात्मजानः अलकविनीताभिः श्रग्भिराकृष्टनाथ विलसतु हृदि गोदा विष्णुचित्तात्मजानः इति विकसितभक्तेरुत्थितां वेङ्कटेशात् बहुगुणरमणीयां भक्तिगोदास्तुतिं यः इति विकसितभक्तेरुत्थितां वेङ्कटेशात् बहुगुणरमणीयां भक्तिगोदास्तुतिं यः इति विकसितभक्तेरुत्थितां वेङ्कटेशात् बहुगुणरमणीयां भक्तिगोदास्तुतिं यः स भवति बहुमान्य श्रीमतो रङ्गभर्तुः चरणकमलसेवां शाश्वतीमभ्युपैष्यन् स भवति बहुमान्य श्रीमतो रङ्गभर्तुः चरणकमलसेवां शाश्वतीमभ्युपैष्यन् स भवति बहुमान्य श्रीमतो रङ्गभर्तुः चरणकमलसेवां शाश्वतीमभ्युपैष्यन् कवितार्किकसिंहाय कल्याणगुणशालिने
श्रीमते वेंकटेशाय वेदांत गुरवे नमः वादित्विव शिरोभंग पंचानन पराक्रमः श्रीमान् वेंकटनाथार्य चिरं विजयतां भुवि श्रीमते निगमान्त महादेशिकाय नमः।